स्कन्धौ दिव्यायुध पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामदग्न्यजेत्। मध्यं पातु खरध्वंसी नाभिं जाम्बरदाश्रयः। सुग्रीवेशकटी पातु शक्तिने हनुमत्प्रभुः। ऊरु रघुपत्तम पातु रक्षकुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तकः। पादौ विभीषण श्रीद पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृती पठेत् स चिरायो सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योमचारिणश्छद्मचारिणः न दृष्टमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिमुक्तिं च विन्दति। जगज्जैत्रेकमन्त्रेण रामनाम्नाभिरक्षितं य कण्ठे धारये तस्य करस्था सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुद्धकौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमासनप्रभुः। तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्ड्रीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलाशिनो दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ। शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुस्मतां रक्षकुलनिहन्तारौ त्रायतां।